नमो मानसायै जगत्कारु जगद्गौरी मानसा सिद्धयोगिनी वैष्णवी नागभगिने शैवी नागेश्वरी तथा जगत्कारु प्रियस्ति कमाता विषहारती च महाज्ञानयुता चैव सा देवी विश्वपूजिता द्वादशैतानि नामानि पूजाकाले च पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च नागभीते च शयने नागग्रस्ते च मन्दिरे नागक्षते महादुर्गे नागवेष्टितविग्रहे इदं स्तोत्रं पठिष्यन्तु मुच्यते नात्र संशयः नित्यं पठेत्यहन्तृदृश्य नागवर्गः पलायन्ते नागौ गम्भूषणं कृत्वा स भवेत् नागवाहनः नागासनो नागतल्पो महासिद्धो भवेन्नरः दद्यात् सर्वसमृद्धिं च पौत्रपौत्रादिसन्ततिम् आयुष्यं दीर्घमारोग्यं सर्वत्र विजयं दिशेत्।